अथ द्वादशस्तोत्रे अष्टमोऽध्यायः। वन्दिता शेषवन्द्योर्वृन्दारकं चन्दनाचर्चितोदारपीनांसकम् इन्दिरा चञ्चलापाङ्गनीराजितं मन्दरोद्धारिवृत्तोद्भुजा भोगिनं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। सृष्टिसंहारलीलाविलासाततं पुष्टषाड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपुष्टानुशिष्टप्रजासंश्रयं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। उन्नतप्रार्थिताशेषसंसाधकं सन्नतालौकिकानन्ददश्रीपदं भिन्नकर्माशय प्राणिसम्प्रेरकं तन्न किं नेति विद्वत्सु मीमांसितं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। विप्रमुख्यैः सदा वेदवादोन्मुखैः सुप्रतापैः क्षितिशेश्वरैश्चार्चितम् अप्रतर्क्योरुसं विद्गुणं निर्मलं सप्रकाशादरानन्दरूपं परं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। अत्ययो यस्य केनापि न क्वापि प्रत्ययो यद्गुणेषु उत्तमानां परः सत्यसङ्कल्पएको वरेण्यो वशी मत्यनो नैः सदा वेदवादोदितः प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां दृश्यतामित्यजेशार्चितं नश्यतां दूरगं सर्वदाप्यात्मगं वश्यतां स्वेच्छया सज्जनेष्वागतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। अग्रजं यस्य सर्जाजमग्र्याकृतिं विग्रहो यस्य सर्वे गुणा एव हि उग्राद्योऽपि यस्यात्मजाग्र्यात्मजः सद्गृहीतः सदा यः परं दैवतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। अच्युतो यो गुणैर्नित्यमेवाखिलैः प्रच्युतो शेषदोषैः सदा पूर्तितः उच्यते सर्ववेदोरुवादैरजः स्वर्चितो ब्रह्मरुद्रेन्द्रपूर्वैः सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् अखण्डमण्डलम्। धार्यते येन विश्वं सदा जादिकं वार्यते शेषदुःखं निजध्यायिनां पार्यते सर्वमन्यैर्न यत्पार्यते कार्यते चाखिलं सर्वभूतैः सदा प्रीणयामो वासुदेवं
देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् सर्वपापानि यत् संस्मृते संक्षयं सर्वदा यान्ति भक्त्या विशुद्धात्मनां शर्वगुर्वादिगीर्वाणसंस्थानदः कुर्वते कर्म यत् प्रीतये सज्जनाः प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् अक्षयं कर्म यस्मिन् परे स्वल्पितं प्रक्षयं यान्ति दुःखानि यन्नामतः अक्षरो योजरः सर्वदैवामृतः कुक्षिगं यस्य विश्वं सदा जादिकं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् नन्दितीर्थोरुसन्नामिनो नन्दिनः सन्दधानः सदा नन्ददेवे मतिं मन्दहासारुणापाङ्गदत्तोन्नतिं नन्दिताशेषदेवादिवृन्दं सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् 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 इति 12 स्तोत्रे 8मोऽध्यायः।